तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमीलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने। विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमान व्यवसितां ययोः कान्त्या यान्त्या शशिकिरण सारूप्यशरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगती। समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्या परिणतेर्यदा दत्ते दोषात् गुणमखिलमद्भ्यः पय इव। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तञ्जननि महतीं ताञ्च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयार्द्राया दृष्टिशिशिरमुपचारं रचयति। तटिद्वन्तं शक्त्या तिमिरपरिपन्थे स्फुरणया स्फुरन्नानारत्ना भरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तन्त्रिभुवनम्।